सर्वेभ्यः नमो नमः। सुप्रभातं च। अद्य भरतमुनेः नाट्यशास्त्रस्य ताण्डवलक्षणं नाम्नि चतुर्थ अध्यायस्य अङ्गहारविकल्पनं शृणुमः। अतः परं प्रवक्ष्यामि ह्यङ्गहारविकल्पनं प्रसार्योत्क्षिप्य चक्करौ समपादं प्रयोजयेत् व्यंसितापसृतं सव्यं हस्तमूर्ध्वं प्रसारयेत् प्रत्यालीढं ततः कृत्वा तथैव च निकुट्टकम् ऊरुद्वृत्तं ततः कुर्यादाक्षिप्तं स्वस्तिकं ततः नितम्बकरिहस्तं च कडिच्छिन्नं च योगतः स्थिरहस्तो भवेदेष त्वङ्गहारो हरप्रियः तलपुष्पापविद्धे द्वे वर्तितं स निकुट्टकम् ऊरुद्वृत्तं तथा क्षिप्तम् उरोमण्डलमेव च नितम्बं करिहस्तं च कडिच्छिन्नं तथैव च एषे पर्यस्तको नाम त्वङ्गहारो हरोद्भवः अलपद्मकसूचीं च कृत्वा विक्षिप्तमेव च आवर्तितं ततः कुर्यात् तथैव च निकुट्टकम् ऊरुद्वृत्तं तथा क्षिप्तम् उरोमण्डलमेव च करिहस्तं कडिच्छिन्नं सूचीविद्धो भवेदयम् अपविद्धं तु करणं सूचीविद्धं तथैव च उद्वेष्टितेन हस्तेन त्रिकं तु परिवर्तयेत् उरोमण्डलकौ हस्तौ कडिच्छिन्नं तथैव च अपविद्धोऽङ्गहारश्च विज्ञेयोऽयं प्रयोक्तृभिः करणं नो पुरं कृत्वा विक्षिप्तालातके पुनः पुनराक्षिप्तकं कुर्यादुरोमण्डलकं तथा नितम्बं करिहस्तं च कडिच्छिन्नं तथैव च आक्षिप्तकः स विज्ञेयो ह्यङ्गहारः प्रयोक्तृभिः उद्वेष्टितापविद्धस्तु करः पादो निकुट्टितः पुनस्तेनैव योगेन वामपार्श्वे भवेदथ उरोमण्डलकौ हस्तौ नितम्बं करिहस्तकं कर्तव्यं स कडिच्छिन्नं नृत्ते तूद्घट्टिते सदा पर्यायोद्वेष्टितौ हस्तौ पादौ चैव निकुट्टितौ कुञ्चितावञ्चितौ चैव ह्यूरुद्वृत्तं तथैव च चतुरश्रं करं कृत्वा पादेन च निकुट्टकं भुजङ्गत्रासितं चैव करं चोद्वेष्टितं पुनः परिच्छिन्नं च कर्तव्यं त्रिकं भ्रमरकेन तु करिहस्तं कडिच्छिन्नं विष्कम्भः परिकीर्तितः दण्डपादकरं कृत्वा विक्षिप्याक्षिप्य चैव हि व्यंसितं वामहस्तं च सह पादेन सर्पयेत् चतुरश्रं करं कृत्वा पादेन च निकुट्टकं भुजङ्गत्रासितं चैव करं चोद्वेष्टितं पुनः निकुट्टकद्वयं कार्यम् आक्षिप्तं मण्डलोरसि करिहस्तं कडिच्छिन्नं कर्तव्यम् अपराजिते कुट्टितं करणं कृत्वा भुजङ्गत्रासितं तथा रेजितेन तु हस्तेन पताकं हस्तमादिशेत् आक्षिप्तकं प्रयुञ्जीत ह्युरोमण्डलकं तथा लताख्यं स कडिच्छिन्नं विष्कम्भापस्यते भवेत् त्रिकं सुबलितं कृत्वा नूपुरं करणं तथा भुजङ्गत्रासितं सव्यं तथा वैशाखरेचितम् आक्षिप्तकं ततः कृत्वा परिच्छिन्नं तथैव च बाह्यभ्रमरकं कुर्यात् उरोमण्डलमेव च नितम्बं करिहस्तं च कडिच्छेदं तथैव च मत्ता क्रीडो भवेदेष ह्यङ्गहारो हरप्रियः रेचितं हस्तपादं तु कृत्वा वृश्चिकमेव च पुनस्तेनैव योगेन वृश्चिकं सम्प्रयोजयेत्
निकुट्टकं तथा चैव सव्यासव्यकृतं क्रमात् लदाख्यः सकटिच्छेदो भवेत् स्वस्तिकरेचिते पार्श्वे तु स्वस्तिकं बद्ध्वा कार्यं त्वर्थनिकुट्टकम् द्वितीयस्य च पार्श्वस्य विधि स्यादयमेव हि ततश्चक्रमावर्त्य ऊरुपृष्ठे निपातयेत् ऊरुद्वृत्तं ततः कुर्यात् आक्षिप्तं पुनरेव हि नितम्बं करिहस्तं च कडिच्छिन्नं तथैव च पार्श्वस्वस्तिक इत्येष ह्यङ्गहारः प्रकीर्तितः वृश्चिकं करणं कृत्वा लदाख्यं हस्तमेव च तमेव च करं भूयो नासाग्रे सन्निकुञ्जयेत् तमेवोद्वेष्टितं कृत्वा नितम्बं परिवर्तयेत् करिहस्तं कडिच्छिन्नं वृश्चिकापसृते भवेत् कृत्वा नूपुरवादं तु तथा क्षिप्तकमेव च कडिच्छिन्नं च कर्तव्यं सूचीविद्धं तथैव च नितम्बं करिहस्तं चाप्युरोमण्डलकं तथा कडिच्छिन्नं ततश्चैव भ्रमरः सच्चितः मत्तल्लिकरणं कृत्वा करमावर्त्य दक्षिणं कपोलस्य प्रदेशे तु कार्यं सम्यक् निकुञ्जितम् अपविद्धं तथा चैव तलसंस्फोटसंयुतं करिहस्तं कडिच्छिन्नं मत्तस्खलितके भवेत् दोलैः करैः प्रचलितैः स्वस्तिकापसृतैः पदैः अञ्जितैर्वलितैर्हस्तैस्तलसङ्घट्टितैस्तथा निकुट्टितं च कर्तव्यम् ऊरुद्वृत्तं तथैव च करिहस्तं कडिच्छिन्नं मदाद्विलसिते भवेत् मण्डलस्थानकं कृत्वा तथा हस्तौ च रेचितौ उत्खट्टितेन पादेन मत्तल्लिकरणं भवेत् आक्षिप्तं करणं चैव ह्युरोमण्डलमेव च कडिच्छिन्नं तथा चैव भवेत्तु गतिमण्डले समपादं प्रयुज्याथ परिच्छिन्नं त्वनन्तरम् आविद्धेन तु पादेन बाह्यभ्रमरकं तथा वामसूच्यात्वतिक्रान्तं भुजङ्गत्रासितं तथा करिहस्तं कडिच्छिन्नं परिच्छिन्ने विधीयते शिरसस्तु परिस्थाप्यौ स्वस्तिकौ विच्युतौ करौ ततः सव्यं करं चापि गात्रमानम्य रेचयेत् पुनरुत्थापयेत् तत्र गात्रमुन्नम्य रेचितं लदाख्यौ च करौ कृत्वा वृश्चिकं सम्प्रयोजयेत् रेचितं करिहस्तं च भुजङ्गत्रासितं तथा आक्षिप्तकं प्रयुञ्जीत स्वस्तिकं पादमेव च पराङ्मुखविधिर्भूय एवमेव भवेदिह करिहस्तं कडिच्छिन्नं परिवृत्तकरेचिते रेचितौ सह गात्रेण ह्यपविद्धकरौ तथा पुनस्तेनैव देशेन गात्रमुन्नम्य रेचयेत् कुर्यान्नूपुरपादं च भुजङ्गत्रासितं तथा रेचितं मण्डलं चैव बाहुशीर्षे निकुञ्जयेत् ऊरुद्वृत्तं तथा क्षिप्तम् उरोमण्डलमेव च करिहस्तं कडिच्छिन्नं कुर्यात् वैशाखरेचिते आद्यं तु जनितं कृत्वा पादमेकं प्रसारयेत् तथैवालातकं कुर्यात् त्रिकं तु परिवर्तयेत् अञ्जितं वामहस्तं च गण्डदेशे निकुट्टयेत् कडिच्छिन्नं तथा चैव परावृत्ते प्रयोजयेत् स्वस्तिकं करणं कृत्वा व्यंसितौ च करौ पुनः अलातकं प्रयुञ्जीत ऊर्ध्वजानु निकुञ्जितम् अर्धसूचि च विक्षिप्तम् उद्वृत्ताक्षिप्तके तथा करिहस्तं कडिच्छिन्नम् अङ्गहारे ह्यलातके निकुट्य वक्षसि करावूर्ध्वजानु प्रयोजयेत् आक्षिप्तं स्वस्तिकं कृत्वा त्रिकं तु परिवर्तयेत् उरोमण्डलकौ हस्तौ नितम्बं करिहस्तकं कडिच्छिन्नं तथा चैव पार्श्वच्छेदे विधीयते सूचीं वामपदं दद्यात् विद्युद्भ्रान्तं च दक्षिणं
दक्षिणेन पुनः सूजीं विद्युद्भ्रान्तं च वामकं परिच्छिन्नं तथा चैव त्रिगं तु परिवर्तयेत् लदाख्यं संकटिच्छिन्नं विद्युद्भ्रान्तश्च सस्मृतः कृत्वा नूपुरपादं तु सव्यवामौ प्रलम्बितौ करौ पार्श्वे ततस्ताभ्यां विक्षिप्तं सम्प्रयोजयेत् ताभ्यां सूची तथा चैव त्रिगं तु परिवर्तयेत् लदाख्यं संकटिच्छिन्नं कुर्यादुत्पृत्तके सदा आलीडव्यंसितौ हस्तौ बाहुशीर्षे निकुट्टयेत् नूपुरश्चरणो वामस्तथालातश्च दक्षिणः तेनैवाक्षिप्तगं कुर्यात् उरोमण्डलगौकरौ करिहस्तं कटिच्छिन्नम् आलीढे सम्प्रयोजयेत् हस्तं तु रेजितं कृत्वा पार्श्वमानम्य रेजयेत् पुनस्तेनैव योगेन गात्रामानम्य रेजयेत् कार्यं नूपुरपादं च भुजङ्गत्रासितं तथा रेजितं करणं कार्यम् उरोमण्डलमेव च कटिच्छिन्नं तु कर्तव्यम् अङ्गहारे तु रेजिते नूपुरं करणं कृत्वा त्रिगं तु परिवर्तयेत् व्यंसितेन तु हस्तेन त्रिगमेव विवर्तयेत् पादं चालातकं कृत्वा सूजीमत्रैव योजयेत् करिहस्तं कटिच्छिन्नं कुर्यादाच्युरिते सदा रेजितौ स्वस्तिकौ पादौ रेजितौ स्वस्तिकौ करौ कृत्वा विश्लेषमेवं तु तेनैव विधिना पुनः पुनरुत्क्षेपणं चैव रेजितेनैव कारयेत् उद्वृत्ताक्षिप्तके चैव ह्युरोमण्डलमेव च नितम्बं करिहस्तं च कटिच्छिन्नं तथैव च आक्षिप्तरेजिते त्वेष करणानां विधिस्मृतः विक्षिप्तं करणं कृत्वा हस्तपादमुखानुगं वामसूची सहकृतं विक्षिप्पेत् वामकं करं वक्षस्थश्च भवेत् सव्यो वलिदं त्रिगमेव च नूपुराक्षिप्तके चैव ह्यर्थस्वस्तिकमेव च नितम्बं करिहस्तं च ह्युरोमण्डलगं तथा कटिच्छिन्नं च कर्तव्यं सम्भ्रान्ते नृत्तयोक्तृभिः अवक्रान्तक्रमं कृत्वा व्यंसितं हस्तमेव च कुर्यादुद्वेष्टितं चैव ह्यर्थसूचिं तथैव च विक्षिप्तं सकटिच्छिन्नम् उद्वृत्ताक्षिप्तके तथा करिहस्तं कटिच्छिन्नं कर्तव्यम् अपसर्पिते कृत्वा नूपुरपादं च द्रुतमाक्षिप्य चक्रमात् पादस्य चानुगौ हस्तौ त्रिगं च परिवर्तयेत् निकुट्टकरपादं चाप्युरोमण्डलगं पुनः करिहस्तं कटिच्छिन्नं कार्यमर्थनिकुट्टके द्वात्रिंशदेते सम्प्रोक्ता ह्यङ्गहाराद्विजोत्तमाः चतुरो रेजकांश्चापि गदतो मे निबोधत पादरेजक एकः स्यात् द्वितीयः कटिरेजकः कररेजस्तृतीयः स्यात् चतुर्थः कण्डरेजकः रेजिताख्यः पृथग्भावे वलने चाभिधीयते उद्वाहनात् पृथग्भावात् वलनाच्चापि रेचकः पार्श्वात् पार्श्वे तु गमनं स्खलितैश्चलितैः पदैः विविधैश्चैव पादस्य पादरेचक उच्यते त्रिगस्योद्वर्तनं चैव कटिवलनमेव च तथापसर्पणं चैव कटिरेचक उच्यते उद्वर्तनं परिक्षेपो विक्षेपः परिवर्तनं विसर्पणं च हस्तस्य हस्तरेचक उच्यते उद्वाहनं सन्नमनं पार्श्वात् पार्श्वे च सन्नतिः भ्रमणं चापि विज्ञेयो ग्रीवाया रेचको बुधैः रेचकैरङ्गहारैश्च नृत्यन्तं वीक्ष्य शङ्करं सुकुमारप्रयोगेन नृत्यन्तीं चैव पार्वतीं मृदङ्गभेरी पडहैर्झञ्झाडिण्डिमगोमुखैः पणवैर्दुर्दुरैश्चैव सर्वातोद्यैः प्रवादितैः दक्षयज्ञे विनिहते
सन्ध्याकाले महेश्वरः नानाङ्गहारैः प्रानृत्य लयतालवशानुगम् पिण्डीबन्धांस्ततो दृष्ट्वा नन्दिभद्रमुखागणाः चक्रुस्ते नाम पिण्डीनां बन्धमासां सलक्षणम् ईश्वरस्येश्वरी पिण्डी नन्दिनश्चाभिपट्टसी चण्डिकाया भवेत् पिण्डी तथा वै सिंहवाहिनी साक्ष्यपिण्डी भवेत् विष्णुः पद्मपिण्डी स्वयंभुवः शक्रस्यैरावती पिण्डी छशपिण्डी तु मान्मथी शिखी पिण्डी कुमारस्य रूपपिण्डी भवेत् श्रियः धारापिण्डी च जाह्नव्याः पाशपिण्डी यमस्य च वारुणी च नदीपिण्डी याक्षी स्यात्थनदस्य तु हलपिण्डी बलस्यापि सर्पपिण्डी तु भोगिनां गानेश्वरी महापिण्डी दक्षयज्ञविमर्दिनी त्रिशूलाकृति संस्थानात् रौद्री स्यात् अन्धगद्विषः एवमन्यास्वपि तथा देवतासु यथाक्रमं ध्वजभूताः प्रयोक्तव्याः पिण्डीबन्धासु चिह्निताः रेजका अङ्गहाराश्च पिण्डीबन्धास्तथैव च सृष्ट्वा भगवता दत्तास्तन्दवे मुनये तथा तेनाभिहिततः सम्यक् आनाभाण्डसमन्वितः नृत्तप्रयोगसृष्टो यः स ताण्डव इति स्मृतः ऋषयौजुः यदा प्राप्त्यर्थमर्थानां तज्ञैरभिनयः कृतः कस्मान्नृत्तं कृतं ह्येतत् कं स्वभावमपेक्षते न गीतकार्थसम्बन्धं न चाप्यर्थस्य भावकं कस्मान्नृत्तं कृतं ह्येतत् गीतेष्वासारितेषु च अत्रोच्यते न खल्वर्थं कञ्चिन्नृत्तमपेक्षते किन्तु शोभां प्रजनयेत् इति नृत्तं प्रवर्तितम् प्रायेण सर्वलोकस्य नृत्तमिष्टं स्वभावतः मङ्गल्यमिति कृत्वा च नृत्तमेतत् प्रवर्तितम् विवाहप्रसवावाह प्रमोदाभ्युदयादिषु विनोदकरणं चेति नृत्तमेतत् प्रवर्तितम् अधश्चैव प्रतिक्षेपा भूतसङ्ख्ये प्रवर्तिताः ये गीतगादौ युज्यन्ते सम्यक् नृत्तविभागकाः देवेन चापि सम्प्रोक्तस्तण्डुस्ताण्डवपूर्वकं गीतप्रयोगमाश्रित्य नृत्तमेतत् प्रवर्त्यताम् प्रायेण ताण्डवविधिर्देवस्तुत्याश्रयोद्भवेत् सुकुमारप्रयोगश्च शृङ्गाररससम्भवः तस्य तण्डुप्रयुक्तस्य ताण्डवस्य विधिक्रियां वर्धमानकमासाद्य सम्प्रवक्ष्यामि लक्षणं कलानां वृद्धिमासाद्य ह्यक्षराणां च वर्धनात् वर्धनान् नर्तकीनां च वर्धमानकमुच्यते कृत्वा कुतपविन्यासं यथावदनुपूर्वशः आसारितप्रयोगस्तु ततः कार्यः प्रयोक्तृभिः तत्र तूपोहनं कृत्वा तन्द्रीगानसमन्वितं कार्यः प्रवेशो नर्तक्या भाण्डवाद्यसमन्वितः विशुद्धकरणायां तु जात्यां वाद्यं प्रयोजयेत् गीत्या वाद्यानुसारिण्या तदश्चारीं प्रयोजयेत् वैशाखस्थानकेनेह सर्वरेचकचारिणी पुष्पाञ्जलिधरा भूत्वा प्रविशेद्रङ्गमण्डपम् पुष्पाञ्जलिं विसृज्याथ रङ्गपीठं परीत्य च प्रणम्य देवताभ्यश्च तदोऽभिनयमाचरेत् यत्राभिनेयं गीतं स्यात् तत्र वाद्यं न योजयेत् अङ्गहारप्रयोगे तु भाण्डवाद्यं विधीयते समं रिक्तं विभक्तं च स्फुटं शुद्धप्रहारजं नृत्ताङ्गग्राहिवाद्यज्ञैर्
वाद्यं योज्यं तु ताण्डवे प्रयुज्य गीतवाद्ये तु निष्क्रामे नर्तकी ततः अनेनैव विधानेन प्रविशन्त्यपराः पृथक् अन्याश्चानुक्रमेणाथ पिण्डीं बध्नन्ति या स्त्रियः तावत् पत्यस्तगः कार्यो यावत् पिण्डे न बध्यते पिण्डीं बद्ध्वा ततः सर्वा निष्क्रामेयुस्त्रियस्तुताः पिण्डीबन्धेषु वाद्यं तु कर्तव्यमिह वादकैः पत्यस्तगप्रमाणेन चित्रौखकरणान्वितं तत्रोपवाहनं भूयः कार्यं पूर्ववदेव हि ततश्चासादितं भूयो गायनस्तु प्रयोजयेत् पूर्वेणैव विधानेन प्रविशे चापि नर्तकी गीतकार्थं त्वभिनयेत् द्वितीयासारितस्य तु तदेव च पुनर्वस्तु भूयो नृत्येन योजयेत् आसारिते समाप्ते तु निष्क्रामे नर्तकी ततः पूर्ववत् प्रविशत्यन्या प्रयोगस्यास एव हि एवं पदे पदे कार्यो विधिरासारितस्य तु भाण्डवाद्ये कृते चैव तथा गाने कृतेऽपि च एका तु प्रथमं युज्यात् द्वे द्वितीयं तथैव च तिस्रो वस्तु तृतीयं तु चतस्रस्तु चतुर्थकं पिण्डीनां विधयश्चैव चत्वारः सम्प्रकीर्तिताः पिण्डी शृङ्खलिका चैव लताबन्धोदभेद्यकः पिण्डीबन्धस्तु पिण्डत्वात् गुल्मशृङ्खालिका भवेत् जालोपनत्था च लता सनृत्तो भेद्यकस्मृतः पिण्डीबन्धः कनिष्ठे तु शृङ्खला तुलयान्तरे मध्यमे च लताबन्धो ज्येष्ठ चैवाथ भेद्यकः पिण्डीनां विविधायोनित्यन्त्रं भद्रासनं तथा शिक्षायोगस्तथा चैव प्रयोक्तव्यः प्रयोक्तृभिः एवं प्रयोगः कर्तव्यो वर्धमाने तपोधनाः गीतानां छन्दगानां च भूयो वक्ष्याम्यहं विधिं यानि वस्तुनि बद्धानि सन्ति चाङ्गकृतानि तो गीतानि तेषां वक्ष्यामि प्रयोगं नृत्तवाद्ययोः तत्रावतरणं कार्यं नर्तक्या सर्वभाण्डिकं क्षेपप्रतिक्षेपकृतं तन्द्रीगानसमन्वितं प्रथमं त्वभिनेयं स्यात् गीतके सर्ववस्तुकं तदेव च पुनर्वस्तु नृत्येनापि प्रदर्शयेत् यो विधिः पूर्वमुक्तस्तु नृत्ताभिनयवादिते आसारितविधौ स स्यात् गीतानां वस्तुकेष्वपि एवं वस्तुनिबद्धानां गीतानां च विधिस्मृतः शृणुताङ्गनिबद्धानां गीतानामपि लक्षणम् य एव वस्तुषु विधिर्नृत्ताभिनयवादिते तमेवाङ्गनिबद्धेषु छन्दकेष्वपि योजयेत् वाद्यं गुर्वक्षरकृतं तथाल्पाक्षरमेव च मुखे सोपोहने कुर्यात् वर्णानां विप्रकर्षतः यदा गीतिवशादङ्गं भूयो भूयो निवर्तते तत्राद्यम् अभिनेयं स्यात् शेषं नृत्येन योजयेत् त्रिपाणिलयसंयुक्तं तत्र वाद्यं प्रयोजयेत् यथा लयस्तथा वाद्यं कर्तव्यमिह वाद्यकैः तत्त्वं चानुगतं चापि ओखं चकरणान्वितं स्थिरे तत्त्वं प्रयोक्तव्यं मध्ये चानुगतं भवेत् द्रुते चौखः प्रयोक्तव्यस्त्वेषवाद्यगतो विधिः छन्दो गीतकमासाद्य त्वङ्गानि परिवर्तयेत् एष कार्यो विधिर्नित्यं नृत्ताभिनयवादिते यानि वस्तुनि बद्धानि तेषामन्दे ग्रहो भवेत् अङ्गानां तु परावृत्ता वादावेव ग्रहो मतः एवमेष विधिः कार्यो गीतेष्वासारितेष्वपि देवस्तुत्याश्रयं ह्येतत्
सुकुमारं निबोधत। स्त्रीपुंसयोस्तु सल्लापो यस्तु कामसमुद्भवः तज्ज्ञेयं सुकुमारं हि शृङ्गाररससम्भवम्। यस्यामवस्थायां नृत्तं योज्यं प्रयोक्तृभिः तत्सर्वं सम्प्रवक्ष्यामि तच्च मे शृणु तद्विजाः। अङ्गवस्तु निवृत्तौ च तथा वर्णनिवृत्तिषु तथा पाभ्युदयस्थाने नृत्तं तज्ञः प्रयोजयेत्। यत्तु सन्दृश्यते किञ्चित् दम्पत्योर्मदनाश्रयं नृत्तं तत्र प्रयोक्तव्यं प्रहर्षार्थगुणोद्भवम्। यत्र सन्निहिते कान्ते ऋतुकालाभिदर्शनं गीतकार्थाभिसम्बद्धं नृत्तं तत्राभिचेष्यते। खण्डिता विप्रलब्धा वा कलहान्तरितापि वा यस्मिन्नङ्गे तु युवतिर्नृत्तं तत्र न योजयेत्। सखी प्रवृत्ते सल्लापे तथा सन्निहिते प्रिये न हि नृत्तं प्रयोक्तव्यं यस्या वा प्रोषितः प्रियः। दूत्याश्रयं यदा तु स्यात् ऋतुकालाभिदर्शनम् औत्सुक्यचिन्तासम्बद्धं न नृत्तं तत्र योजयेत्। यस्मिन्नङ्गे प्रसादं तु गृह्णीयान्नायिकाक्रमात् ततः प्रभृति नृत्तं तु शेषेष्वङ्गेषु योजयेत्। देवस्तुत्याश्रयकृतं यदङ्गं तु भवेदथ महेश्वरैरङ्गहारे उद्धतैस्तत्प्रयोजयेत्। यत्तु शृङ्गारसम्बद्धं गानं स्त्रीपुरुषाश्रयं देवीकृत्यैरङ्गहारे ललितैस्तत्प्रयोजयेत्। चतुष्पदा नर्कुटके खञ्जके परिगीतके विधानं सम्प्रवक्ष्यामि भाण्डवाद्यविधिं प्रति। खञ्जनर्कुटसंयुक्ता भवेद्यात्तु चतुष्पदा पादान्ते सन्निपाते तु तस्यां भण्डग्रहो भवेत्। या ध्रुवा छन्दसा युक्ता समपादा समाक्षरा तस्याः पादावसाने तु प्रदेशिन्याग्रहो भवेत्। कृत्वेगं परिवर्तं तु गानस्याभिनयस्य च पुनः पादनिवृत्तिं तु भाण्डवाद्यैर्नियोजयेत्। अङ्गवस्तुनिवृत्तौ तु वर्णान्तरनिवृत्तिषु तथोपस्थापने चैव भाण्डवाद्यं प्रयोजयेत्। येऽपि चान्तरमार्गास्तु तन्द्रैवाकरणैः कृताः तेषु सूची प्रयोक्तव्या भण्डेन सह ताण्डवे। महेश्वरस्य चरितं य इदं सम्प्रयोजयेत् सर्वपापविशुद्धात्मा शिवलोकं स गच्छति। एवमेष विधिसृष्टस्ताण्डवस्य प्रयोक्तृभिः भूयः किं कथ्यतामन्यन् नाट्यवेदविधिं प्रति। इति भारतीये नाट्यशास्त्रे ताण्डवलक्षणं नाम्नि चतुर्थो अध्यायः समाप्तः। धन्यवादः।